कारिका अस्ति तेन तथापि विवरणं तु वदामि। प्रथमं कारिकां पठामः वयं, तदनन्तरं पुनः तस्य विवरणं करिष्यामि। आर्षज्ञानस्य आर्ष आगमस्य श्रेष्ठता इति विषयः अग्रे गच्छति। यो यस्य स्वमिव ज्ञानं दर्शनं नातिशङ्कते स्थितं प्रत्यक्षपक्षेतं कथमन्यो निवर्तयेत्। पुनरेकवारं वदामि। यो यस्य स्वमिव ज्ञानं दर्शनं नातिशङ्कते स्थितं प्रत्यक्षपक्षेतं कथमन्यो निवर्तयेत्। तर्हि तत्र इदानीं पश्यामः एतस्य विवरणं किमस्ति इति वयं पश्यामः। तत्र एवमस्ति, पश्यतु, पूर्वतनकारिकायां वयम् एवं दृष्टवन्तः, अतीन्द्रियान् असंवेद्यान् पश्यन्ति आर्षेण चक्षुषा ये भावान् वचनं तेषां न अनुमानेन बाध्यते। ऋषीणाम् आर्षेण चक्षुषा यत् ज्ञानं भवति, ऋषयः आर्षेण चक्षुषा पश्यन्ति, तेषाम् आर्षं चक्षुः अस्ति। आर्षं चक्षुः इति तस्य विवरणमपि अस्माभिः दृष्टम्। अलौकिकसमाधिरूपेण तपसा प्राप्तं नेत्रम् इत्युक्ते नेत्रतुल्यं, नेत्रसदृशं धर्मः इति तस्य आशयः। तर्हि तेन चक्षुषा योगधर्मेण यत्किमपि ते पश्यन्ति तस्य वस्तुतः अनुमानेन बाधा तु न भवति इति। ते अतीन्द्रियाः भवन्ति, असंवेद्याः अपि भवन्ति। ते अतीन्द्रियाः भवन्ति, तदनन्तरम् अतीन्द्रियान् असंवेद्यान् भावान् ते ऋषयः आर्षेण चक्षुषा पश्यन्ति इति उक्तम्। तर्हि अस्तु, ऋषीणां वचनं, यद्यपि ऋषीणां वचनम् अनुमानेन न बाध्यते, ऋषीणां वचनम् अनुमानेन न बाध्यते इति सत्यं, तत्पूर्वम् अस्माभिः उक्तम्। अस्तु नाम, तेषाम् आर्षचक्षुः अस्ति, आर्षज्ञानम् अस्ति, न बाध्यते। परन्तु तथापि तद्वचनादि ये प्रवर्तन्ते, तेषां वचनम् अनुसृत्य, तेषां वचनस्य आधारेण ये सामान्याः प्रवर्तन्ते, तेषां का गतिः भवति, तेषां किं भवति, निवृत्तिः शक्या कर्तुम् इति वदति। तेषां निवृत्तिः शक्या कर्तुम् कथम् इत्युक्ते, तेषां तु किमस्ति, ये प्रवृत्तिं ये कुर्वन्ति, ये प्रवर्तन्ते, तेषाम् आर्षज्ञानं तु नास्ति, ऋषीणाम् आर्षज्ञानम् अस्ति। परन्तु तेषाम् अनुचराः ये भवन्ति, तद् आधारीकृत्य ये कार्यं कुर्वन्ति, तेषां तु तथा नास्ति। तर्हि तेषां तु एतेषां ज्ञानम् अनुमानेन न बाध्यते, परन्तु ऋषीणां ज्ञानम् आधारीकृत्य ये सामान्याः प्रवर्तन्ते, तान् अनुमानेन बाधितुं शक्नुवन्ति इति विषयः। ऋषीणां तु न भवति, ऋषीणां तु अङ्गीकृतम् अस्माभिः, अस्तु नाम। परन्तु तत्र किं वदति, तेषां निवृत्तिः केषां, तद्वचनादि ये प्रवर्तन्ते, अर्थात् ऋषीणां वचनं श्रुत्वा ये प्रवर्तन्ते, तेषां परम्परायाम् अन्ये जनाः, अन्ये ये अनुयायिनः ते प्रवर्तन्ते, तेषां निवृत्तिः शक्या कर्तुं, तेषां निवृत्तिः भवति। तेषां तु अनुमानेन बाधा भवति, अनुमानेन तद्वचनप्रामाण्ये संशयोत्पादात्, अनुमानेन तद्वचनप्रामाण्ये, तेषां वचनप्रामाणिकतायां, केषां वचनप्रामाणिकतायां, ऋषीणां।
ऋषीणां वचन प्रामाणिकतायां संशय उत्पादात् इति तत्र संशयः भवितुमर्हति। तत्र संशयः भवितुमर्हति चेत् तेषां तु बाधा भवितुमर्हति। ऋषीणां तु न भवति, परन्तु तेषाम् अनुयायिनां तु भवितुमर्हति। तेषां वचनं प्रमाणीकृत्य ये कार्यरताः भवन्ति तान् कथं तेषां स्थितिः का भवति तान् अनुमानेन बाधितुं शक्यते वा इति पूर्वपक्षम् अथवा इति प्रश्नं मनसि निधाय आचार्यः अग्रिमां कारिकाम् उक्तवान्। यो यस्य स्वमिव ज्ञानं दर्शनं नातिशङ्कते स्थितं प्रत्यक्षपक्षे तं कथमन्यो निवर्तयेत् इति सामान्यश्लोकः। सामान्यकारिका पूर्वोक्तप्रकारेण महद्विवरणं किमपि नास्ति। तत्र पदच्छेदं वदामि। यः यस्य स्वमिव ज्ञानं दर्शनं नातिशङ्कते स्थितं प्रत्यक्षपक्षे तं कथम् अन्यः निवर्तयेत् इति तत्र पदच्छेदः। यः यस्य स्वमिव ज्ञानं दर्शनं न अतिशङ्कते स्थितं प्रत्यक्षपक्षे तं कथम् अन्यो निवर्तयेत् इति अस्ति। अन्वयः एवं भवति। स्वं ज्ञानम् इव स्वमिव इति वदति। स्वमिव ज्ञानं तस्य अन्वयप्रकारः यः यः कोऽपि वा व्यक्तिविशेषः यः यः कोऽपि वा भवतु, अर्थात् एतस्य वचनानुसारं यः कार्यरतः भवति, ऋषीणां वचनानुसारं यः कार्यरतः भवति तादृशः यः स्वं ज्ञानम् इव इत्युक्ते स्वस्य ज्ञानम् इव, स्वस्य प्रत्यक्षं ज्ञानम् इव, अर्थात् स्वस्य प्रत्यक्षं ज्ञानम् इव, स्वस्य प्रत्यक्षं ज्ञानम् इव यस्य दर्शनं स्वमिव ज्ञानं यः स्वं ज्ञानम् इव यस्य दर्शनं, यस्य इत्युक्ते योगिनः इति तत्र योजनीयम् अस्माभिः। यस्य इत्युक्ते यस्य योगिनः। पश्यतु तत्र सर्वं सर्वनामशब्दानां प्रयोगः। यः यः इत्युक्ते यः कोऽपि वा भवतु ऋषीणां वचनानुसारं कार्यरतः यः स्वस्य ज्ञानं स्वं ज्ञानम् इव यस्य योगिनः दर्शनं न अतिशङ्कते, न अतिशङ्कते, न अतिशङ्कते इत्युक्ते तत्र कः न व्यभिचारशङ्कां याति, अर्थात् तत्र व्यभिचारशङ्का एव नास्ति तेषां ज्ञाने, अर्थात् तेषां कस्यापि प्रकारस्य शङ्का नास्ति, न अतिशङ्कते। न एतत् सत्यमस्ति वा न वा इति शङ्का एव नास्ति तेषां। योगिनः ज्ञाने, योगिनः ज्ञानविषये, योगिनः दर्शने, योगिनः दर्शनं न अतिशङ्कते इत्युक्ते न व्यभिचरन्ति अथवा न व्यभिचरन्ति अथवा न व्यभिचारशङ्कां याति इति अस्ति। स्वं ज्ञानमेव अस्ति तस्य कृते, तत् स्वस्य ज्ञानमेव अस्ति योगिनः ज्ञानं। सः एवं न चिन्तयति मम ज्ञानं भिन्नं योगिनः ज्ञानं भिन्नम् इति सः न चिन्तयति। सः चिन्तयति यः स्वं ज्ञानम् इव योगिनः दर्शनं, यदि स्वस्य ज्ञानं, यदि मम यत्किमपि प्रत्यक्षमस्ति तस्य पुनः मम संशयः नास्ति खलु। यद् मम प्रत्यक्षमस्ति तत्र मम संशयः कः अस्ति? अहं किमर्थं संशयम् अनुभवामि? तत्र यत्र अहं जानामि एतत् सत्यमस्ति तत्र अहं किमर्थं संशयम् अनुभवामि? संशयः कुत्र भवति? एतत् मम प्रत्यक्षं नास्ति चेत् संशयः भवति, परन्तु अहं जीवने अहं तदेव अनुभवामि, इदानीं प्रत्यक्षम् अनुभवामि।
ममैव ज्ञानमस्ति तत् ज्ञानं। तेन कारणेन तत्र शङ्का नास्ति, तत्र शङ्कायाः आवश्यकता नास्ति। न अतिशङ्कते, न अतिशङ्कते, शङ्का नास्ति, शङ्कायाः आवश्यकता नास्ति तत्र। तदेव वदति न व्यभिचारशङ्कां याति, न व्यभिचारशङ्कां याति। किमर्थं? तत्र प्रत्यक्षपक्षे स्थितं, प्रत्यक्षपक्षे स्थितं तं कथम् अन्यः निवर्तयेत्? प्रत्यक्षपक्षे स्थितं तं, प्रत्यक्षपक्षे स्थितं तं, तस्य ज्ञानं यः ऋषीणाम् आगमानुसारं कार्यं करोति, तस्य दृष्ट्या ऋषीणां ज्ञानं प्रत्यक्षमिव अस्ति। तर्हि प्रत्यक्षपक्षे स्थितं तं अन्यः कथं निवर्तयेत् इति। अन्यः हेतुवादिनः, शुष्कतार्किकाः हेतुवादिनः, अनुमानप्रमाणाः कथं तं ततः निवर्तयेत् इति। अर्थात् तं निवर्तयितुम् अनुमानप्रमाणेन, अनुमानवादिभिः, हेतुवादिभिः तथा कर्तुं न शक्यते इति स्पष्टं सः उक्तवान्। अर्थात् यदा यः इत्युक्ते ऋषीणां ज्ञानस्य बाधा अपि न भवति, ऋषीणां ज्ञानानुसारं यः कार्यं करोति, कार्यरतः भवति, तस्य ज्ञानमपि प्रत्यक्षमिव अस्ति, तस्यापि बाधा न भवति, तस्यापि बाधा न भवति, तमपि बाधितुं न शक्नोति। कारणं तत् स्वस्य ज्ञानमिव अस्ति, ऋषीणां ज्ञानं। तेन कारणेन तम् अन्यः निवर्तयितुं न शक्नोति इति। अन्यः निवर्तयितुं न शक्नोति इति। अर्थात् सः एकवारं तद् निर्णयं कृतवान्, सः निर्णयः कृतः एव, तम् अन्यः पुनः परिवर्तनं कारयितुं न शक्नोति इति आशयः। कारणं सः जानाति, प्रत्यक्षमिव जानाति सः, पुनः कथं परिवर्तनं कर्तुं शक्नोति इति तस्य। तर्हि ऋषिप्रोक्त कार्येषु तत्र किमस्ति? स्व अनुभवतुल्यमस्ति इत्यर्थः। ऋषिप्रोक्त कार्याणि अथवा ऋषिप्रोक्तः आगमः तदा आत्मज्ञानतुल्यमस्ति, स्वप्रत्यक्षतुल्यमस्ति इति तस्य आशयः। यदि तत्र तावदेव तत्र वक्तव्यमस्ति, तस्य अत्यं विवरणं नास्ति। कारणं तद् कारणं तत्र पूर्वमुक्तम् आगम ऋषीणाम् आगमस्य अनुमानेन बाधा न भवति इति उक्तम्। इदानीं तद्विहाय अत्र एतदपि उक्तं, ऋषीणाम् आगमस्य तु बाधा न भवति, परन्तु ऋषीणाम् आगमानुसारं ये कार्यरताः भवन्ति तेषां ज्ञानस्यापि बाधा न भवति। ते अपि तमेव मार्गम् अनुसरन्ति, तेषामपि विचाराणाम् आगमैः अनुमानेन बाधा न भवति इति आशयः। इति तत्र उक्त्वा तत्र तावदेव वक्तव्यमस्ति। पुनरेकवारम् अहं तस्य अन्वयं वदामि। यः यस्य ज्ञानं स्वं ज्ञानम् इव यस्य दर्शनं न अतिशङ्कते। यस्य दर्शनं नाम योगिनः दर्शनं न अतिशङ्कते, न व्यभिचारशङ्कां याति। तर्हि पुनः तत्र अतएव इति योजनीयम् अस्माभिः अन्वयार्थम्। अतएव प्रत्यक्षपक्षे स्थितं तं, प्रत्यक्षपक्षे स्थितं तं किम् अन्यः कथं निवर्तयेत्, अन्यः कथं निवर्तयेत् इति। कोऽपि वा तस्य परिवर्तनं कर्तुं न शक्नोति इति तस्य आशयः। यदि तावदेव तस्मिन् विषये विवरणं करणीयमस्ति इति अहं पश्यामि। एकवारं पठित्वा अग्रिमकारिकां प्रति गच्छामः। यो यस्य स्वमिव ज्ञानं दर्शनं नातिशङ्कते
दर्शनं नातिशङ्कते नातिशङ्कते स्थितं प्रत्यक्षपक्षेतं स्थितं तं प्रत्यक्षेतं प्रत्यक्षपक्षेतं कथमन्यो निवर्तयेत् कथमन्यो निवर्तयेत्। एवम् अग्रिमा कारिकां पठामः। इदं पुण्यमिदं पापम् इदं इदं पुण्यमिदं पुण्यमिदं पापम् एतस्मिन् पतद्वये इति पापम् एतस्मिन् पदद्वये आचण्डालं मनुष्याणाम् आचण्डालं मनुष्याणां अल्पं शास्त्रप्रयोजनम् अल्पं अल्पं शास्त्रप्रयोजनम् शास्त्रप्रयोजनम् इदं पुण्यमिदं पापम् इदं पुण्यमिदं पापम् एतस्मिन् पतद्वये एतस्मिन् एतस्मिन् पदद्वये पदद्वये आचण्डालं मनुष्याणाम् आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम् अल्पं अल्पं शास्त्रप्रयोजनम् पश्यतु एवमस्ति अत्र धर्माधर्मव्यवस्था अस्ति। धर्माधर्मव्यवस्था अथवा पापपुण्यव्यवस्था, धर्माधर्मव्यवस्था वा भवतु पापपुण्यव्यवस्था वा भवतु, धर्माधर्मव्यवस्था वा भवतु पापपुण्यव्यवस्था वा भवतु, एतद् वस्तुतः आगमपूर्वकमस्ति इति वदति। एतद् अनुमानेन न भवति, आगमपूर्वकं भवति। किमर्थम् इत्युक्ते यदा उदाहरणं वयं वदामः, अत्र यत्किमपि कार्यं वयं कृतवन्तः इह कृतानां कर्मणां देहादूर्ध्वम् इष्टानिष्टफलप्राप्तिः भविष्यति इति ऋषिवचनानुसारिणाम् आप्तानां वचनबलादेव सर्वैः मनुष्यैः शास्त्रोपदेशं विना ब्राह्मणत्वादि जातिरिव निस्सन्दिग्धं मन्यते, तदैव अनुगम्यते च। किमस्ति? इह कृतानां कर्मणाम्, अस्मिन् जन्मनि वयं यानि कर्माणि वयं कुर्मः तेषां सर्वेषामपि कर्माणाम् इष्टानिष्टफलप्राप्तिः तु भविष्यत्येव। पुण्यकर्माणि कुर्वन्ति तर्हि इष्टं फलं प्राप्नोति, पापकर्माणि कुर्वन्ति तर्हि अनिष्टं फलं प्राप्नोति इति भविष्यति, अनिष्टफलप्राप्तिः भविष्यति इति ऋषिवचनानुसारिणाम् आप्तानां वचनबलादेव ज्ञायते। एतत् सर्वं केन उक्तम्? एतत् सर्वं ऋषिभिः ऋषिवचनानुगुणम् उक्तमस्ति। ऋषिवचनानुसारिणाम् आप्तानां वचनबलम्, ऋषिवचनानां ये अनुसरणं कुर्वन्ति तादृशाः आप्ताः। आप्ताः इत्युक्ते रागादिवशादपि न अन्यथावादी आप्तः, यः रागादिकारणेन न भिन्नं वदन्ति इति रागादिवशादपि न अन्यथावादी आप्तः। तर्हि तादृशानाम् आप्तानां वचनबलादेव सर्वैः मनुष्यैः शास्त्रोपदेशं विना एव मन्यन्ते, निस्सन्दिग्धं मन्यन्ते। तस्य कृते विशिष्टशास्त्रोपदेशस्य वा तर्कस्य वा एतस्य कापि आवश्यकता नास्ति। तस्य केवलम् एकमेव प्रमाणमस्ति, किम्? एतत् सर्वम् एवं ऋषीणां वचनानुसारं चलति। तत्र तस्मिन् विषये आचार्यः वदति, कारणं तदपि आगमस्यैव महत्त्वमस्ति, ऋषीणां ज्ञानपूर्वकम् आगमस्यैव श्रेष्ठता कारणेन तद्भवति, तत्रापि अनुमानादिकं न चलति इति वदति। सर्वेषामपि शास्त्राणाम् आगमानां तावत् किञ्चित् प्रयोजनम् अस्ति एव इति वदति।
इदं पुण्यम् इदं पापम् इत्येतस्मिन् पदद्वये आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम् इति वदति। इदं पुण्यम् इदं पापम् इत्येतस्मिन् पदद्वये आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम् इति पदच्छेदः। तत्र वयम् अन्वयं पश्यामः। एषः अपि अत्यन्तः सरलः श्लोकः, अत्यन्तः सरलः श्लोकः। सामान्यविषयः अत्र अत्र किमपि शास्त्रप्रतिपादनं किमपि नास्ति, सामान्य आगमस्य श्रेष्ठतां प्रतिपादयति। इदं पुण्यम्, एतत् पुण्यकार्यम् अस्ति। इदं पापम् इति, अर्थात् इदं पुण्यम् इदं पापम् इति। एतत् पुण्यमस्ति एतत् पापमस्ति इति एतस्मिन् पदद्वये अपि इत्युक्ते एतस्यां बोधप्रक्रियायाम्, इद पदद्वयं नाम अत्र बोधप्रक्रिया उच्यते, बोधप्रक्रिया अस्ति। अर्थात् पापपुण्यचिन्तनं नाम बोधप्रक्रिया अस्ति, मानसिकी प्रक्रिया अस्ति खलु, बोधस्य प्रक्रिया अस्ति। एतत् पुण्यम् एतत् पापम् इति प्रक्रिया नाम बुद्धिप्रक्रिया, बोधस्य प्रक्रिया भवति। एतत् पदद्वयम् एतस्मिन् पदद्वये अपि, अर्थात् एतत् किं पुण्यं किं पापम् इति निर्णयार्थम्। पुण्यमिदं पापम् इति भवन्तः कथं वक्तुं शक्नुवन्ति? तस्य कृते किं कथं वक्तुं शक्यते? अर्थात् वयं वदामः एतत् न करणीयम्, एतत् न करणीयम्, एतत् करणीयम्, एतत् करोति चेत् पुण्यं प्राप्नोति, एतत् करोति चेत् पापं प्राप्नोति इत्यादि इत्यादि। यदा वयं यदा यदा तादृशनियमाः तु कृताः सन्ति, तर्हि तस्य बोधप्रक्रिया निमित्तम् आचण्डालं मनुष्याणां, चण्डालपर्यन्तम्, आचण्डालम् इति चण्डालपर्यन्तं मनुष्याणां तत्र एतत् पुण्यमिदं पापम्। इदानीं वयं पश्यामः, कमपि सामान्यमानवं पृच्छतु गत्वा एतत् पुण्यं किमस्ति पापं किमस्ति इति, काश्चन विषयान् ते जानन्ति। एतत् पुण्यमस्ति एतत्, ते किं क्या अस्माकं विश्वविद्यालयम् आगत्य वेदान्तदर्शनशास्त्रेषु MA पदवीं स्वीकृतवन्तः वा? तथा नास्ति। कमपि सामान्यं पृच्छतु, अत्यन्तसामान्यं जनं पृच्छतु, एकं पुण्यकार्यं वदतु, एकं पापकार्यं वदतु इति, निश्चयेन कोऽपि वा वदति एतत् पुण्यमस्ति एतत् पापमस्ति। कः आधारः तस्य एवं वक्तुं? सः किमपि ग्रन्थं पठितवान् वा? सः दर्शनशास्त्रेषु PhD कृतवान् वा? किमपि नास्ति, तत् किमपि नास्ति, केवलम् आगमप्रमाणेन ऋषीणां वचनानि परम्परया श्रुत्वा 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 तत्र किं भवति? एतत् पुण्यम् एतत् पापम् इति आचण्डालं मनुष्याणां किं भवति? अल्पं शास्त्रप्रयोजनं भवति इति। आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनं भवति इति। किञ्चित् किं भवति? शास्त्रप्रयोजनम् आगमप्रयोजनं तु भवति परम्परया। तदेव तत्र एतत् पुण्यं शास्त्रप्रयोजनम् अल्पं, शास्त्रप्रयोजनम् आचण्डालं मनुष्याणां शास्त्रप्रयोजनम् अल्पम् अस्ति, किञ्चित् अस्ति एव, किञ्चित् अस्ति, अन्यथा एतत् अवगन्तुं न शक्यते। किञ्चित् आगमप्रयोजनम् अस्ति इति कृत्वैव ते अवगन्तुं शक्नुवन्ति एतत् पुण्यमस्ति एतत् पापमस्ति इत्यादिकम् अवगन्तुं शक्नुवन्ति।
तत्र तदेव तत्र व्याख्याने दत्तमस्ति। व्याख्याने तत्र वदति एतादृशीं ख्यातिं प्राप्त ऋषीणां वचनं यत् पामराः अपि जनाः शास्त्रम् अनधीत्यापि ऋषिवचनानुसारी आप्तवचन विश्वासादेव पुण्यं पापं च जानन्ति। सामान्य पामराः अपि जनाः शास्त्रम् अनधीत्य अपि ते शास्त्रं वा किमपि न जानन्ति। ते बहु महान्तः गुरवः सन्ति, तेषां छात्राः शिष्याः अपि न सन्ति। ते कस्यापि छात्रः नास्ति, स प्रतिदिनं वेदान्तशास्त्राणि न शृण्वन्ति, किमपि नास्ति। तथापि पामराः अपि जनाः शास्त्रम् अनधीत्य अपि शास्त्राध्ययनम् अकृत्वा अपि ऋषिवचनानुसारी आप्तवचन विश्वासादेव ऋषिवचनानुसारी ऋषीणां वचनानुसारी किम् आप्तवचन विश्वासादेव इदं पुण्यम् इदं पापम् इति जानन्ति। तद् कथं केनापि ऋषिवचनानुसारिणः निवर्तयितुं शक्या इति भावः। तर्हि तादृशं चिन्तनं कोऽपि वा तर्केण वा हेतुवादेन परिवर्तनं कर्तुं न शक्नोति इत्याशयः। तर्हि सर्वे पंडितः आरभ्य पामरपर्यन्तं सर्वेषामपि आगमस्य किञ्चित् प्रयोजनं तु अस्ति एव इति तस्य कथनस्य आशयः। तत्र यदा उदाहरणं तत्र वयं यदा भवन्तः जानन्ति न स्थेयम् अस्थेयं चौर्यं न करणीयं, चौर्यं करोति चेत् पापः भवति इति सर्वे जानन्ति। अस्थेयं यस्य कस्यापि दाहः पिपासा अस्ति तस्मै जलं देयं, यः बुभुक्षितः भवति तस्मै भोजनं देयं, यः शरणम् आगच्छति सः न त्यक्ताज्यः। यदा मम जीवनेन मयि यः शरणं प्राप्नोति अर्थात् मम सहायेन सः जीवितुम् इच्छति, यदि अहं किञ्चित् दयां करोमि एकस्य जीवनं भवति तर्हि तादृशः तस्य त्यागः न करणीयः। यः शरणम् आयाति तस्य त्यागः न करणीयः। स्त्री बाल वृद्धाः सन्ति तैः सह करुणया वर्तितव्यम्। दुःखितानां कृते आश्वासः करणीयः इत्यादि कार्याणि तत्र पुण्यकार्याणि पापकार्याणि एतत् सर्वं तत्र अस्ति इति जनाः जानन्ति। तर्हि तत्र किमस्ति एतादृश विषयान् कोऽपि अन्यः किं कर्तुं शक्नोति वा? अनुमानेन वा हेतुवादेन वा तर्केण वा एतादृशान् विचारान् बाधितुं न शक्नोति इत्यर्थः। एतत् सर्वं प्रबलमस्ति, तद् प्रबलमेव तिष्ठति। तत्र हेतुवादः कार्यं न करोति, अनुमानप्रमाणं कार्यं न करोति इति एतस्य आशयः। इत्युक्ते आगमस्य प्रयोजनं सर्वेषाम् अस्ति, केवलम् एकस्य नास्ति, पण्डितस्य इति नास्ति। आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम्, अल्पं शास्त्रप्रयोजनं तु अस्ति एव, तत्र संशयः एव नास्ति, तत्र कोऽपि संशयः नास्ति अस्मिन् विषये इति आचार्यः अत्र वक्तुम् इच्छति। तर्हि तादृश प्रमाणानि भवन्ति, तद् तर्कसहायं विना स्वयं प्रमाणितमस्ति, तद् स्वयं प्रमाणमस्ति इति अग्रे तत्र पुनः प्रतिपादनं भवति। एतावदेव वक्तव्यमस्ति। एकवारम् अन्वयं पश्यामः, अन्वयं दृष्ट्वा वयम् अग्रे गच्छामः। इदं पुण्यम् इदं पापम्, इदं पुण्यम् इदं पापम् इति एतस्मिन् पदद्वये अपि आचण्डालं मनुष्याणां किमस्ति? अल्पं शास्त्रप्रयोजनम् इति। कुत्रचित् समं शास्त्रप्रयोजनम् इत्यपि अस्ति, कुत्रचित् अल्पं शास्त्रप्रयोजनम् इत्यपि अस्ति। अहं न जानामि भवतां पुस्तके कः पाठः इति,
अचण्डालं मनुष्याणाम् एतदेव पुस्तकमस्ति चेत् अल्पं शास्त्रप्रयोजनम् इति अस्ति। कुत्रचित् अचण्डालं मनुष्याणां समं शास्त्रप्रयोजनम् इत्यपि अस्ति। एनिवे उभयमपि भवतु, अल्पं वा भवतु, स्वल्पं वा भवतु, समं वा भवतु, अर्थः समानः, तत्र भेदः नास्ति। एवं तर्हि वयम् एकवारं पठामः। इदं पुण्यमिदं पापम् इदं पुण्यमिदं पुण्यमिदं पापम् पापम् इत्येतस्मिन् पदद्वये इत्येतस्मिन् पदद्वये आचण्डालं मनुष्याणाम् आचण्डालं मनुष्याणाम् अल्पं शास्त्रप्रयोजनम् अल्पं शास्त्रप्रयोजनम् शास्त्रप्रयोजनम्। एकनिमेषः, मम एक अर्जेण्ट् फोन् आयाति, इदानीं कट् भवति, वयं पुनः आगच्छामः। भवती आफ् कृत्वा ऑन् करोति चेदपि चलति तदाभ्यन्तरे।